হ্যাঁ, শুরু করি। ओम नमो भगवते वासुदेवाय। अष्टमोध्याय अक्षर ब्रह्म योग। अर्जुन वाच किं तद ब्रह्म किमध्यात्मं किं कर्मो पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमोच्यते अधिजग्ग कथं क्वत्र देहेऽस्मिन् मधुसूदन प्रयाण काले च कथं ज्ञेयोऽसि नियतात्मभिः। श्री भगवान उवाच अक्षरं ब्रह्म परमं स्वभाव अध्यात्ममुच्यते भूत भावोद्भव करो विसर्ग कर्म संगितः अधिभूतं क्षरो भावो पुरुषश्चाधिदैवतम् अधियोगो अहमेवात्र देहे देहोभृतांबर अंतकाले च मामेव स्मरण मुक्त्वा कलेवरम् यप्रयाति समद्भावं याति नास्तत्र संशयो यं यं वापि स्मरण भावं तजत्तन्ते कलेवरम् तं तम् अवैति कौन्तेय सदा तद्भाव भावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुद्ध च मय्युर्पितो मनो बुद्धि मामेव असंशयम् अभ्यासो योगयुक्तेन चेतसा नन्नगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनोरनियांसम् अनुस्मरेय सर्वाक्ष साधातारम् अचिन्तरूपम् आदित्यवर्णं तमस परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव ध्रुवोर्मध्ये प्राणमावेश्य संज्ञाक् सततं पुरुषम् उपैति दिव्यम् तमक्षरं वेद वदन्ति विशन्ति यद् यतयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहिणो प्रवक्ष्ये। स्वर्गद्वाराणि संयम्य मनोहृदि निरुद्ध च मूर्धाध्यायात्मनो प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरणमामनो स्मरन् यप्याति तजन देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभो पार्थ नित्ययुक्तस्य योगिनः मामुपेत्तो पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानो संसिद्धिं परमां गताः आब्रह्मो भुवनाल्लोका पुनरावर्तिनर्जुन मामुपेत्तु तु कौन्तेय पुनर्जन्मो न विद्यते सहस्रयुगपर्यन्तम् अर्हर्यद् ब्रह्मणो विदु रात्रियुग सहस्रान्तां ते अहोरात्र विदो जनाः अव्यक्ताद् वक्तयोः सर्वा प्रभवन्त अहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्त संगके भूतग्रामो स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे अवशपार्थ प्रभवत्त अहरागमे परस्तस्मात् तु भावो अन्नव्यक्तवक्तात् सनातनः या सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो अक्षर इत्युक्तो
समाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषो स परपार्थ भक्त्या लब्धस्तनन्नया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निज्योतिरहश्रुत्य षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मो ब्रह्मविदो जनाः। धूमरात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चन्द्रमसं ज्योति योगी प्राप्य निवर्तते। शुक्लकृष्णे गतिध्येते जागतो शश्यते मति एकया याप्त अनावृत्तिम् अन्यया वर्तते पुनः नैते स्थिति पार्थ जानन् योगी मुच्यति कश्चन। तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्यम्। इति श्री महाभारते शतसहस्रं संहितायां वैयासिकां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्याय। ओम जदक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओम तत्सत् ओम तत्सत् ओम तत्सत्।